श्रीमद्रामायणे आदिकाव्ये किष्किन्धाकाण्डे 61तमः सर्गः। ततस्तद्दारुणं कर्म दुष्करं सहसा कृतम् आचचक्षे मुनेः सर्वं सूर्यानुगमनं तथा। भगवन् व्रणयुक्तत्वात् लज्जया चाकुलेन्द्रियः परिश्रान्तो न शक्नोमि वचनं परिभाषितुम्। अहं चैव जटायुश्च संघर्षाद् गर्वमोहितौ आकाशं पतितौ दूरात् जिज्ञासन्तौ पराक्रमम्। कैलासशिखरे बद्ध्वा मुनीनामग्रतः पणम् रविः स्यादनुयातव्यः यावदस्तं महागिरिम्। अथावां युगपत्प्राप्तौ अपस्यावमहीतले रथचक्रप्रमाणानि नगराणि पृथक् पृथक्। क्वचिद्वादित्रघोषश्च क्वचिद्भूषणनिस्वनः गायन्तीः स्माङ्गना बह्वीः पश्यावो रक्तवाससः। तूर्णमुत्पत्य चाकाशम् आदित्यपदमास्थितौ आवामालोकयावस्तत् वनं शाद्वलसंस्थितम्। उपलैरिव सञ्छन्ना दृश्यते भूः शिलोच्चयैः आपगाभिश्च संवीता सूत्रैरिव वसुन्धरा। हिमवांश्चैव विन्ध्यश्च मेरुश्च सुमहागिरिः भूतले सम्प्रकाशन्ते नागा इव जलाशये। तीव्रः स्वेदश्च खेदश्च भयं चासीत्तदावयोः समाविशतमोहश्च ततो मूर्च्छा च दारुणा। न च दिज्ञायते याम्या न चाग्नेयी न वारुणी युगान्ते नियतो लोकः हतो दग्ध इवाग्निना। मनश्च मे हतं भूयः चक्षुः प्राप्यतु संश्रयम् यत्नेन महता ह्यस्मिन् मनः सन्धाय चक्षुषी। यत्नेन महता भूयः भास्करः प्रतिलोकितः तुल्यः पृथ्वी प्रमाणेन भास्करः प्रतिभाति नौ। जटायुर्मामनापृच्छ्य निपपातमहीं ततः तं दृष्ट्वा तूर्णमाकाशात् आत्मानं मुक्तवानहम्। पक्षाभ्यां च मया गुप्तः जटायुः न प्रदह्यत प्रमादात् तत्र निर्दग्धः पतन् वायुपथादहम्। आशङ्के तं निपतितं जनस्थाने जटायुषम् अहं तु पतितो विन्ध्ये दग्धपक्षो जडीकृतः। राज्याच्च हीनो भ्रात्रा च पक्षाभ्यां विक्रमेण च सर्वथा मर्तुमेवेच्छन् पतिष्ये शिखराद्गिरेः। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 61तमः सर्गः।